हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा लयः प्रत्यूहानां लहर्विगतिर्बोधजलधे कथादर्पक्षुभ्यत्कथककुलकोलाहलफलम् हरत्वन्तर्ध्वान्तं हयवदरहेशाहलहलः ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा संध्याकाचिदन्तर्निशायाः प्रज्ञादृष्टेरन्यलश्रीरपूर्वा वक्रे वेदान् धातुमेवाधिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा विज्ञानघनस्वरूपम् विज्ञानविश्वानरदीक्षम् दयानिधिम् देहभृतां शरण्यम् देवं हयग्रीवमहं प्रपद्ये ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा पुरुषेयैरविवाक् प्रपञ्चैः अध्यापिते भूतिमदृष्टमानाम् सुवर्णहं मुग्धैः त्वयैव कारुण्यतो नाथ कटाक्षणीयः ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा क्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयो विद्यपदेश्यराजः स्फुरन्ति सर्वे तव शक्तिलेशैः ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा भविष्यन्नियतं विरिञ्चो वाचान्निधे वञ्चितभागधेयः दैत्यापनीतान् दयैव भूयोऽपि अध्यापयिष्योरिनमान् न चेत् ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा तडोलाम्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं तेनैव देवत्रिदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा सप्तदन्तोः आदस्थिवान्मन्त्रमयं शरीरम् अखण्डसारैः वशां प्रदानैः आप्यायनं व्योम सदां विधत्से ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा मूलमेतत्प्रतिभाजितत्वं या मूलमाम्नाय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः स्वामक्षरामक्षरमातृकान्ते ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा व्याकृताद्याकृतवानसित्वं नामानि रूपाणि चयानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठाम् वागीश्वरत्वां त्वदुपज्ञवाचः ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा विश्वन्तविलोभनीयाम् मूर्त्यन्तवानन्तसुधा प्रसूतिम् विपश्चितश्चेतसि भावयन्तो वेलामुदारामिव दुग्धसिन्धो ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा गतं पश्यति यस्वरात्वाम् मणिषिणां मानसराजहंसम् स्वयं गुरो भागविवादभागः किं कुर्वते तस्य गिरो यथार्ह ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा क्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूखैः वाचां प्रवाहैर्निवारितैस्ते मन्दाकिनीं मन्दयितुं शमन्ते ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा अविन्भवद्यानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गे शिवानन्दध्वमङ्कुरन्तम् ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा प्रतीचाहृदयेन धन्याः प्रध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दवयोधिमन्तः वयोभिरक्ष्णां परिवाहयन्ति ओम वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा निरानुभावास्त्वदीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विभश्चितो नाथ तरन्ति मायाम् वैहारि